सौराष्ट्र सोमनाथञ्च श्रीशैल्यं मल्लिकार्जुनं उज्जैनं महाकालं ओङ्कारं ममलेश्वरं पर्ल्यावैद्यनाथञ्च टाकिन्या भीमाशङ्करं सेतुवन्दे तु रामेशं नागेशं दारुकावने वाराणस्यात्तु विश्वेशं त्र्यम्बकं गौतमीतटे हिमालये तु केदारं मेषंशं शिवालये एततानि ज्योतिर्लिङ्गानि सायं प्रातः पठेन्नर सप्तजन्मकृतं पापं स्मरणं विषयन्ति इति श्रीद्वादश ज्योतिर्लिङ्गः सौराष्ट्र सोमनाथञ्च श्रीशैल्यं मल्लिकार्जुनं उज्जैनं महाकालं ओङ्कारं ममलेश्वरं पर्ल्यावैद्यनाथञ्च टाकिन्या भीमाशङ्करं सेतुवन्दे तु रामेशं नागेशं दारुकावने वाराणस्यात्तु विश्वेशं त्र्यम्बकं गौतमीतटे हिमालये तु केदारं मेषंशं शिवालये एततानि ज्योतिर्लिङ्गानि सायं प्रातः पठेन्नर सप्तजन्मकृतं पापं स्मरणं विषयन्ति इति श्रीद्वादश ज्योतिर्लिङ्गः सौराष्ट्र सोमनाथञ्च श्रीशैल्यं मल्लिकार्जुनं उज्जैनं महाकालं ओङ्कारं ममलेश्वरं पर्ल्यावैद्यनाथञ्च टाकिन्या भीमाशङ्करं सेतुवन्दे तु रामेशं नागेशं दारुकावने वाराणस्यात्तु विश्वेशं त्र्यम्बकं गौतमीतटे हिमालये तु केदारं मेषंशं शिवालये एततानि ज्योतिर्लिङ्गानि सायं प्रातः पठेन्नर सप्तजन्मकृतं पापं स्मरणं विषयन्ति इति श्रीद्वादश ज्योतिर्लिङ्गः